श्रीमद् वाल्मीकिरामायणं युद्धकाण्डं सप्तदशः सर्गः। इत्युक्त्वा परुषं वाक्यं रावणं रावणानुजः आजगाम मुहूर्तेन यत्र रामस्य लक्ष्मणः। कवि तं मेरुक्षिकराकारं दीप्तामिव शतद्रूतां गगनस्तं महीस्तास्ते ददृशुर्वानराधिपाः। देवाच्यम् अनुचरांस्तस्य चत्वारो भीमविक्रमाः। तेपि वर्मायुर्गोपेता भूषणोत्तमभूषिताः। स च मेघाचलप्रख्यो वज्रायुधसमप्रभः। वरायुधधरो वीरो दिव्याभरणभूषितः। तमात्म पञ्चमं दृष्ट्वा सुग्रीवो वानराधिपः। वानरैः सह दुर्दश चिन्तयामास बुद्धिमान्। चिन्तयित्वा मुहूर्तं तु वानरास्तानुवाचः। हनुमत् प्रमुखान् सर्वान् इदं वचनमुत्तमं। एष सर्वायुधोपेतश्चतुर्भिः सह राक्षसैः। राक्षसोऽभ्येति पश्यत् वमस्मान् हन्तुं संशयः। सुग्रीवस्य वच श्रुत्वा सर्वे ते वानरोत्तमाः। शालानुद्यम्य शैलांश इदं वचनम् अब्रुवन्। शीघ्रं व्याधिशनो राजन् वधायैषां दुरात्मनां। निपतन्ति हता यावद्धरण्यामल्प चेतनाः। तेषां सम्भाषमाणानाम् अन्योन्यं स विभीषणः। उत्तरं तीरमासाद्य स्वस्थ एव व्यतिष्ठत। स उवाच महाप्राज्ञः स्वरेण महता महान्। सुग्रीवं तांश सम्प्रेक्ष्य स्वस्थ एव विभीषणः। रावणो नाम दुर्वृत्तो राक्षस राक्षसेश्वरः। तस्याहमनुजो भ्राता विभीषण इति श्रुतः। तेन सीता जनस्थानात् धृता हत्वा जटायुषं। रुद्धा च विवशादीना राक्षसीभिः सुरक्षिता। तमहं हेतुभिर्वाक्यैर्विविधैश्च न्यदर्शयम्। साधु निर्यात्य तां सीता रामायेति पुनः पुनः। स च न प्रतिजग्राह रावणः कालचोदितः। उच्यमानं हितं वाक्यं विपरीत इवौषधम्। सोऽहं परुषितस्तेन दासवच्चावमानितः। त्यक्त्वा पुत्रांश दारांश राघवं शरणं गतः। निवेदयत मां क्षिप्रं राघवाय महात्मने। सर्वलोकशरण्याय विभीषणमुपस्थितम्। एतत्तु वचनं श्रुत्वा सुग्रीवो लघुविक्रमः। लक्ष्मणस्याग्रतो रामं संरब्धमिदमब्रवीत्। प्रविष्टशत्रुसैन्यं हि प्राप्तशत्रुरतकृतः अतर्कितः शत्रुरतर्कितः प्रविष्टशत्रुसैन्यं हि प्राप्तशत्रुरतर्कितः। निहन्यादन्तरं लब्ध्वा उलूको वायसानिव। मन्त्रे व्यूहेन ये चारे युक्तो भवितुमर्हसि। वानराणां च भद्रं ते परेपां च परन्तप। अन्तर्धानगता हेते राक्षसा कामरूपिणः। शूराश्च निकृतिज्ञाश्च तेषां जातु न विश्वसेत्। प्रणिधि राक्षसेन्द्रस्य रावणस्य भवेदयम्। अनुप्रविश्य सोऽस्मासु भेदं कुर्यान्न संशयः। अथवा स्वयमेवैष छिद्रमासाद्य बुद्धिमान्। अनुप्रविश्य विश्वस्ते कदाचित् प्रहरेदपि।
मित्राट विबलं चैव मैलभृत्यबलं तथा मौलभृत्यं मृत्यबलं तथा मित्राट विबलं चैव मौलभृत्यबलं तथा सर्वमेतद्बलं ग्राह्यं वर्जयित्वा द्विषद्बलं प्रकृत्या राक्षसो ह्येष भ्राता मित्रस्य वै प्रभो आगतशरिपु साक्षात् कथमस्मिंश्च विश्वसे रावणस्यानुजो भ्राता विभीषण इति श्रुतः चतुर्भिः सह रक्षोभिर्भवन्तं शरणं गतः रावणेन प्रणीतं हि तमवेहि विभीषणं तस्याहं निग्रहं मन्ये क्षमं क्षमवतां वर राक्षसो जिग्मया बुद्ध्या सन्दिष्टो यमिहातगतः प्रहर्तुं मायया छन्नो विश्वस्ते त्वयि चानघ प्रविष्ट शत्रुसैन्यं हि प्राज्ञ शत्रुततर्कितः शत्रुरतर्कितः निहन्त्या दन्तरं लब्ध्वा उलूक इव वायसम् वद्यतामेष तीव्रेण दण्डेन सचिवैः सह रावणस्य नृशंसस्य भ्राता शेष विभीषणः एवमुक्त्वा तु तं रामं सरब्धो वाहिनीपतिः वाक्यज्ञो वाक्यकुशलं ततो मौनमुपागमत् सुग्रीवस्य तु तद्वाक्यं श्रुत्वा रामो महाबलः समीपस्थानुवाचेदं हनुमत् प्रमुखान् कपीन् यदुक्तं कपिराजेन रावणावरजं प्रति वाक्यं हेतुमदत्यर्थं भवद्भिरपि च श्रुतम् सुहृदामर्थकृच्छ्रेषु युक्तं बुद्धिमता सदा समर्थेनोपसन्देष्टुं शाश्वतीं भूमि भूतिमिच्छताम् इत्येवं परिपृष्टास्ते स्वं स्वं मतमदन्द्रिताः सोपचारं तदा राममूचुः प्रियचिकीर्पवः अज्ञातं नास्ति ते किञ्चित् त्रिषु लोकेषु राघव आत्मानं पूजयन् राम पूजयन् राम आत्मानं पूजयन् राम पृच्छस्यस्मान् सुहृत्तया त्वं हि सत्य सत्यव्रतशूरो धार्मिको दृढविक्रमः परीक्षकारी स्मृतिमान् निसृष्टात्मा सुहृत्सु च तस्मादेकैकशस्ताव ब्रुवन्तु सचिवास्तव हेतुतो मतिसम्पन्ना समार्थाश्च पुनस्तथा इत्युक्ते राघवायात मतिमानङ्गदोग्रतः विभीषणपरीक्षार्थम् उवाच वचनं हरिः शत्रो सकाशात् सम्प्राप्तः सर्वथा तर्क्यम् एव हि विश्वासनीय सहसा न कर्तव्यो विभीषणः छादायित्वात्मभावम् चरन्ति षटयु बुद्धयः प्रहरन्ति च रन्ध्रेषु सोऽनर्थः सुमहान् भवेत् अर्थानर्थौ विनिश्चित्य व्यवसायं भजेत्तः गुणतः सङ्ग्रहं कुर्यात् दोषतस्तु विसर्जयेत् यदि दोषो महांस्तस्मिन् त्यज्यतामभि अविशाशङ्कितं गुणान् वापि बहून् ज्ञात्वा सङ्ग्रह क्रियतां नृप शरभस्त्वत निश्चित्य सार्थं वचनमब्रवीत् क्षिप्रमस्मिन्न रुद्व्याघ्र क्षारः प्रतिविधीयतां प्रणिधाय हि चारेण यथावत् सूक्ष्मबुद्धिना परीक्ष्य च ततः कार्यो यथा न्यायं परिग्रहः जाम्बवांस्ततः सम्प्रेक्ष्य शत्रुबुद्ध्या विचक्षणः वाक्यं विज्ञापयामास गुणवद्दोष वर्जितं बद्धवैराच्च पापाच्च राक्षसेन्द्राद् विभीषणः आदेशकाले सम्प्राप्तः सर्वथा शक्यतामयम्
ततो मैन्दस्तु सम्प्रेक्ष्य नयापनय कोविदः वाक्यं वचनसम्पन्नो बभाषे हेतुमुत्तरम् अनुजो नाम तस्यैष रावणस्य विभीषणः पृच्छिता मधुरेणायं शनैर्नरपतीश्वर भावमस्य हि तु विज्ञाय तत्त्वतस्त्वं करिष्यसि यदि दुष्टो न दुष्टो वा बुद्धिर्भूर्वं नरर्षभ अत संस्कारसम्पन्नो हनुमान् सचिवोत्तमः उवाच वचनं श्लक्ष्णम् अर्थवन्मधुरं लघु न भवन्तं मतिश्रेष्ठं समर्थं वदतां वरम् अतिशाययितुं शक्तो बृहस्पतिरपि ब्रुवन् न वादानापि सङ्घर्षान् नाधिक्यान्न च कामतः वक्ष्यामि वचनं राजन् यथार्थं रामगौरवान् अर्थानर्था निमित्तं हि यदुक्तं सचिवैस्तव तत्र दोषं प्रपश्यामि क्रिया न ह्युपपद्यते वृते नियोगात् सामर्थ्यम् अवबोद्धुं न शक्यते सहसा विनियोगोऽपि दोषवान् प्रतिभाति मे आरप्रणिहितं युक्तं यदुक्तं सचिवैस्तव अर्थयस्यासवं सम्भावान् तत्र कारणं नोपपद्यते अदेशकाले सम्प्राप्त इत्ययं यद्विभीषणः विवक्षा तत्र मे स्थीयं तां निबोध यथामति एष देशश्च कालश्च भवतीह यथा तथा पुरुषात् पुरुषं प्राप्य तथा दोषगुणावपि दौराज्ञं रावणे दृष्ट्वा विक्रमं च तथा त्वयि युक्तमागमनम् ह्यत्र सदृशं तस्य बुद्धितः आज्ञातरूपैः पुरुषैः स राजन् पृच्छतामिति यदुक्तमत्र मे प्रेक्षा काचिदस्ति समीक्षिता पृच्छ्यमानो विशङ्केत सहसा बुद्धिमान् वचः तत्र मित्रं प्रदुष्येत मिथ्यापृष्टं सुखागतम् अशक्यं सहसा राजन् भावो बोद्धुं परस्य वै अन्तरेण स्वरैर्भिर्नैः पुण्यं पश्यतां वृषम् न त्वस्य ब्रुवतो जातु लक्ष्मण लक्ष्यते दुष्टभावता प्रसन्नं वदनं चापि तस्मान्मे नास्ति संशयः अशङ्कितम मतिस्वस्थो न षटः परिसम् असर्पति न चास्य दृष्टवागस्ति तस्मान्मे नास्ति संशयः आकारच्छाद्यमानोऽपि न शक्यो विनिगूहितुं बलाद्धि विवृणोत्येव भावमन्यर्गतं नृणम् नृणां देशकालोपपन्नं च कार्यं कार्यविदाम्बर सफलं कुरुते क्षिप्रं प्रयोगेणाभिसंहितम् उद्योगं तव सम्प्रेक्ष्य मिथ्यावृत्तं च रावणं बालिनं च हतं श्रुत्वा सुग्रीवं चापि शेचितं राज्यं प्रार्थयमानस्तु बुद्धिपूर्वमिहागतः एतावत्तु पुरस्कृत्य विद्यते तस्य सङ्ग्रहः यथाशक्तिमयोक्तं तु राक्षसस्यार्जवं प्रति प्रमाणं त्वं हि शेषस्य श्रुत्वा बुद्धिमताम्बर इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे सप्तदशः सर्गः